सरस्वती समुपासकाः श्रोतारः अभिवादनम्। स्वागतमस्तु भवतां समेषां संस्कृत साप्ताहिक्याः सातिशये महत्वपूर्णे नूतने अस्मिन् 25तमे अंके। अहमस्मि लता। सर्वादौ कोरोना महामारीं विरुध्य प्रवर्तमाने संघर्षे देशः संगच्छध्वमिति मन्त्रं समाश्रयति। भवन्तोऽपि अत्र उपायत्रयस्य परिपालन पुरस्सरं सहभागितां कुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदूरताम् अनुपालयन्तु, पाणिपादं च प्रक्षालयन्तु। श्रोतारः यथा विदन्ति एव भवन्तः यत् संस्कृतभाषां प्रतिजनं प्रापयितुम् आकाशवाणी प्रतिसप्ताहं प्रस्तौति संस्कृत साप्ताहिकी नामाख्यं कार्यक्रमम्। साम्प्रतं सगौरवं ब्रवीमि यत् भगवतः शिवस्य अनुकम्पया भवतां च स्नेहानुरागेण परिपालितोऽयं कार्यक्रमः अद्य स्वीयं 25तमम् अंकं प्रपूरयति। कथं तावत् विलम्बः? सुधियां सुखनिमित्तं सुभाषितेन समारभामहे अद्यतनं कार्यक्रमम्। सुमधुरकण्ठेन सुभाषितं गायति दिव्यानन्द झाः। समः क्षमा धृतिस्तेजः सन्तोषः सत्यवादिता ह्रीरहिंसा व्यसनिता दाक्ष्यं चेति सुखावहा। इंद्रिय संयम, क्षमा, धैर्य, तेज, संतोष, सत्य बोलना, लज्जा, अहिंसा, दुर्व्यवहार का अभाव तथा दक्षता, ये सभी सुख देने वाले हैं। श्रोतारः साम्प्रतम् अग्रिमोऽनुभागः प्रसङ्गः प्रस्तूयते। अत्र संस्कृते उपनिबद्धां पदावलीं सुमधुरध्वनिना गायति नरेन्द्र दत्त सेमवालः। प्रातः स्मरामि गणनाथमनाथ बन्धुम् सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादितुरनायकवृन्दवन्द्यम् प्रातर्नमामि चतुराननवन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रम् पुत्रविलासचतुरम् शिवयोः शिवाय नित्यं भजाम्यभयदं खलु भक्तशोक दावानलं गणविभो वरकुञ्जरास्यम् अज्ञानकाननविनाशनः व्यवाह उत्साहवर्धनमहं सुतमीश्वरस्य। सम्मान्याः श्रोतारः, सरामो अग्रे इदानीं साप्ताहिक्यो वार्ताः प्रसारयिष्यन्ते, यत्र अधिविश्वं प्रवर्तमानगतिविधीन् समाहृत्य समासेन समुपस्थापयति सुषमा कुमारी। प्रधानमन्त्रिणा नरेन्द्रमोदिना सप्ताहेऽस्मिन् गुजरातराज्ये विभिन्न विकास परियोजनाः शुभारम्भिताः। केन्द्रेण देशव्यापि सूच्यन्तः प्रवेशौषधमित्यभियानाय आवश्यक दिङ्निर्देशाः प्रकाशिताः। भारतदेशेन आत्मनिर्भर भारत अभियानाय नव विकास बैंकेन साकं अर्बुदात्मक डॉलर मित ऋण सन्धिपत्रं हस्ताक्षरितम्। सप्ताहेऽस्मिन् 1/7/1990 वर्षे पाकिस्तानेन सार्धं सञ्जाते युद्धे विजयः बांग्लादेशस्य च उदयसंवृतौ विजय दिवसः आमानितः। भारतीय अंतरिक्ष अनुसंधान परिषदा श्रीहरिकोटातः सञ्चारोपग्रहः CMS-01 इत्यस्य प्रक्षेपणं विहितम्। प्रधानमन्त्री नरेन्द्रमोदी बांग्लादेशीय प्रधानमन्त्री शेख हसीना च मध्ये आन्तर्जालीय सञ्चारमाध्यमेन पारस्परिक सहयोगं सुदृढयितुं शिखरोपवेशनं सञ्जातम्।
कृषिमन्त्रिणा नरेन्द्र सिंह तोमरेण कृषकाणां कृते कृषक सम्बद्ध विधि पुरस्सरं पत्रमेकं विलिखितम्। ब्रिटेन देशीय प्रधानमन्त्रिणा प्रधानमन्त्रिणं नरेन्द्र मोदिनं आगामि वर्षे आयोजयिष्यमाणाय G7 इत्यस्य शिखरोपवेशनाय आमन्त्रितः। श्रोतारः, सुरभारती समुपासकानां सुष्ठु कार्यबलं हि जनान् अत्र क्षेत्रे अभिनवाचारं प्रति आकर्षयति। अतः अत्र ज्ञान विज्ञान प्रभागे संस्कृतम् अधिकृत्य रतानां विशिष्टानां विदुषां साक्षात्कारः प्रस्तूयते। एतदर्थम् अद्य अस्मदीया अतिथि वर्तते डॉ जहां आरा। उत्तरप्रदेशस्य दूरग्रामवासिनी जहां आरा संस्कृत अनुसन्धान क्षेत्रे अद्भुतं सातिशयं रोचकं च कार्यं व्यदधात्। संस्कृतं प्रति भवत्याः अनुराग प्रेरणादिकान् विचारान् विज्ञातुं संवादं साधयति सुनीलः जोशी। संस्कृत भाषायां बाल्यकालादेव रुचिमती भारतीय शास्त्राणाम् अनन्य शोधार्थिनी संस्कृतस्य पुनरुत्थानं शोधकार्यद्वारा सबलं विश्वपटले विस्ताररता साहित्य सेवा व्रतिनी डॉक्टर जहां आरा अद्य संस्कृत साप्ताहिकी इति कार्यक्रमस्य 25 संस्करणे विशेष शोभा वर्तते। नमस्क्रिया अभिनन्दनं च स्वीकरोतु मान्य महोदये जोशी सुनीलस्य अस्य आकाशवाणी परिवार पक्षतोऽपि। भूयांसि नमांसि सुनील जोशी वर्या। डॉक्टर जहां आरा महाभागे मदीया जिज्ञासा अतितरां वर्धते, अतः सर्वादौ प्रष्टुम् ईहे यत् संस्कृत भाषां प्रति आकर्षणं कथं जातम्? संस्कृत समर्पित सर्वस्वायाः भवत्याः यात्रा कथं प्रारब्धा? मन्ये अस्यां यात्रायां नूनं रोचकता अनुभूता स्यादेव भवत्या। सत्यमुक्तं भवता इदं मानवजीवनं वास्तविकरूपेण अत्यधिकं सारगर्भितं वर्तते, रोचकं विद्यते। जीवनस्य यात्रेयं नित्यप्रति अस्मान् सर्वान् उल्लासं यच्छति, साहं प्रददाति, विश्वासं च ददाति, निज संस्कृतेः रक्षायै प्रेरयति। संस्कृत भाषा मानव जीवनं संस्कारयुक्त विधानस्य संस्कृतिः अस्ति। अहं यादृश परिवेशादागच्छामि तस्मिन् परिवेशे सद्विचाराणाम् उत्तम अभिव्यक्तीकरणस्य, उत्तम संस्काराणाम्, उत्तम जीवन मूल्यानां च सर्वदा जीवने सन्धारणस्य चर्चा भवति। मम प्रिय पित्रा कुफ्रानुल हई महोदयेन तथा च मदीय मात्रा अफरोज जबी महोदया मयि सर्वदा आत्मविश्वासस्य रक्षायै समुपदिष्टा। संस्कृत भाषाद्वारेण च मदीय भारत गौरव रक्षा समुपदिष्टा। संस्कृतं प्रति मम आकर्षणम् अस्याः भाषायाः जीवातुभूतं विद्यते। इयं भाषा मानवस्य सर्वोच्च बौद्धिक चेतनायाः प्रकाशोत्सवो वर्तते। बाल्यकालादेव अस्य महतोदेशस्य भारतस्य अनन्तज्ञानराशिम् अवगन्तुं मम प्रबला जिज्ञासा आसीत्। अतएव मया निजराष्ट्रस्य सांस्कृतिकं वृत्तम् अधिगन्तुं विपुल संस्कृत साहित्यं मूलाधारत्वेन चितम्। मुस्लिम परिवारे जन्मवशात् कदापि धार्मिक विरोधः अथवा कीदृशोऽपि भेदभावः अद्यावधि मया नैव सम्मुखीकृतः। वस्तुतः अयमेव भारतस्य सामाजिक समरसतायाः प्रतीकम् अस्ति। मम अध्ययनम् अथ च अनुसन्धानं मदीया सम्पूर्णा जीवनयात्रा। अद्य मम पतिः जमाल महोदयोऽपि मह्यं संस्कृते कृतिमत्ताम् अर्जयितुं नित्यं प्रेरयति, प्रोत्साहयति च। डॉक्टर जहां आरा महोदये, संस्कृत भाषायां भवती वास्तविकतया एतादृशं किं सौन्दर्यं पश्यसि येन खलु अद्यावधावपि इयं प्राचीन भाषा आधुनिकी प्रतिभाति? वस्तुतः जगतः सर्वासु भाषासु सुन्दरता, मृदुता, लालित्यं, मञ्जुलता च विद्यते, परं संस्कृत भाषायाम् एकात्मकता प्रवर्तनस्य सुन्दरता अस्ति। गीत, संगीत, कला, नृत्यादीनां सहज अभिव्यक्तेः मृदुता अस्ति। वाण्याः प्रतिपदं निर्मलतायाः संस्कारः अस्याः लालित्यं वर्धयति। अहम् आकाशवाण्या माध्यमेन वक्तुमिच्छामि यत् संस्कृतस्य वास्तविक सुन्दरतां यदि द्रष्टुमिच्छामः तदा संस्कृताध्यापनरतानाम् आचार्याणाम् आचार, विचार, व्यवहार, संस्काराः अस्माभिः द्रष्टव्याः। आचार्य-शिष्याः मिलित्वा एनाम् आधुनिकीं कुर्वन्ति। अहम् इदं प्रतिपादयितुम् अत्यन्तं गर्वं, हर्षं, प्रकर्षं, सन्तोषं च अनुभवामि यन्मया अलीगढ़ मुस्लिम विश्वविद्यालये
एमफिल इति शोधस्य अवधौ विद्यामार्तण्डस्य प्रोफेसर सत्यप्रकाश शर्मा वर्यस्य विद्यावारिधिसमये च विद्याभूषणस्य डॉक्टर हिमांशुशेखर आचार्य वर्यस्य पर्यवेक्षकरूपेण मार्गदर्शनं प्राप्तम्। तत्रैव जामिया मिल्लिया इस्लामिया विश्वविद्यालये पीडीएफ इति शोधस्य अवधौ विद्याविभूषणस्य प्रोफेसर गिरीश चन्द्र पंत वर्यस्य मार्गदर्शनं प्राप्तम्। मया यत् संस्कृतवैदुष्यं, संस्कृतानुरक्तिः, संस्कृतमय जीवनं च आचार्याणां दृष्टम्, तदेव मम जीवने संस्कृतस्य वास्तविकं सौन्दर्यं द्योतयति। एतैः छात्रवत्सलैः मनीषिभिः संस्कृताय सर्वस्वं समर्पितमस्ति। एते समये अपि संस्कृतस्य शोभाभूता विद्यन्ते। संस्कृतम् अस्मान् निराचार्यान् प्रति ऋणमुक्तिभावम् उपदिशति। इदमेव संस्कृतभाषायाः सौन्दर्यमस्ति। अहं भवतः माध्यमेन आकाशवाण्याः श्रोतृभ्यः कथयितुम् इच्छामि यत् यथा गुजरातस्य डॉक्टर सलमा कुरैशी पुराणेषु, भोपालस्य डॉक्टर अंजुम परवीनः महाकाव्यसाहित्ये, झारखण्डस्य डॉक्टर इशरत सुल्ताना स्मृतिषु अथ च डॉक्टर हिना आसिफा अर्वाचीना महाकाव्येषु उच्चशोधकार्यं कृतवत्यः, तत् सर्वं संस्कृतस्य सुन्दरतायाः, आधुनिकतायाश्च प्रतीकं विद्यते। डॉक्टर जहारा महाभागे भवत्या महाभारतम् अवलम्ब्य स्वकीयम् उच्चशोधकार्यं कृतं पूर्णम्। कथं परिभावयति विपुलग्रन्थमिमं भवती? वस्तुतः महाभारतस्य प्रत्येकं चरित्रं सनातनं जीवितं च वर्तते। महाभारतस्य पात्रेषु शौर्य, पराक्रमोत्साह, राष्ट्रभक्ति, मातृवन्दना, सत्यस्य च अनुसन्धानं विद्यते। परमार्थावाप्तेः सोपानमस्ति। समाजं संस्कृतं विधातुं वरदानमस्ति। शुभ्रमर्यादां निर्वाहयितुं शिक्षास्ति। सहैव द्वन्द्वे परिवेष्टित विरोधी तत्त्वानां बाहुल्यमपि वर्तते। मह्यं महाभारतस्य प्रत्येकमपि श्लोकः समाजस्य सर्वोत्तम विधानस्य प्राणतत्त्वेन प्रतीयन्ते। अयं ग्रन्थः अनुपम ऐतिहासिक दार्शनिक ग्रन्थो वर्तते। अस्माभिः अस्य अध्ययनम् अवश्यं कर्तव्यम्। इदं सत्यम् अस्ति यत् यदि हास्ति तदन्यत्र, यन्ने हास्ति न तत् क्वचित्। अनेनैव कारणेन मया मामकं व्यापकं शोधकार्यं महाभारते प्रतिबिम्बित अधुनातन सामाजिक समस्यानां निदानम् अधिकृत्य विहितम्। भवत्याः श्रेयः कामयमानाः वयम् आकाशवाणी सदस्याः पौनः पुण्येन धन्यवादान् वितरामः। नमो नमस्ते। भवद्भ्यः अपि हार्दभावैः धन्यवादान् प्रकाशयामि। नमस्कारः। चलो मिलकर एक शुरुआत करें, चलो एक फैसला आज करें, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे। चलो एक इरादा करते हैं, चलो कुछ वादा करते हैं, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे। धीमन्तः श्रोतारः, संस्कृत जगतो वार्ताः श्रोतुं चलामस्तावत् युवराजवर्यं प्रति। महोदय, संस्कृतानुरागिणः किं किं नवम् आचरन्तीति कृपया बोधयतु। रसना इति सुख्यातया मासिक पत्रिकया संस्कृत संवर्धन प्रतिष्ठानेन सम्भूय दिसम्बर मासस्य 18-19 दिनाङ्कयोः संस्कृत माध्यमानां नूतन प्रवणताः इत्येतद् विषयिणी अन्तर्जालीया संगोष्ठी समायोज्यत, यत्र संस्कृत पत्रकारिता सम्बद्धाः भूरि विषयाः परिचर्चिताः। संस्कृत जगतः प्रख्यातो विद्वान् विद्यावाचस्पतिः बी गोविन्दाचार्यः निधनम् उपगतः। असौ 85 वर्षीयः अवर्तत। प्रधानमन्त्रिणा श्रीमोदिना तस्य निधने गहनं दुःखं प्रकटयता प्रोदितं यत् संस्कृत साहित्ये महद् योगदानार्थम् असौ सर्वदा संस्मरिष्यते। संस्कृत ज्योतिष आयुर्वेद इतिहास प्राच्य विद्याशास्त्राणां विद्वान् डॉक्टर शक्तिकुमार शर्मा निधनम् उपगतः। अमुना निज जीवने 50 शोधार्थिभ्यः शोधकार्यस्य मार्गनिर्देशः आसीत् कृतः। असौ राजस्थान प्रशासनद्वारा विद्वत् सम्मानेन ज्योतिष मार्तण्ड अलङ्कारेण च समलङ्कृतः आसीत्। कुरुक्षेत्रे गीता महोत्सवावसरे 2 लक्षमितैः दीपकैः सज्जयिष्यते भगवतः श्रीकृष्णस्य आकृतिः। अद्भुतं परिदृश्यं गीता जयन्त्यां साक्षात्करिष्यन्ति दर्शकाः।
श्रोतारः सविश्वासं ब्रवीमि यत् अग्रिमो बालवल्लरीत्याख्यः क्रमः नूनमेव श्रोतृ जनमनोग्राहिताम् अवलम्बते। अद्यतने प्रभागे अस्मिन् सांगली महाराष्ट्रतः वेदिका रायम् इत्यस्याः सौजन्येन विद्यालयीय छात्रैः प्रस्तुतं बालगीतमिदं श्रूयन्ताम्। श्रोतारः अस्मासु एकत्वभावं भरति अस्मदीया सनातन संस्कृतिः। भाषा माध्यमेनैव एकत्व द्वित्वादि व्यवहारान् आश्रयामो वयम्। सत्यपि भाषागत वैविध्ये कथं देशः एकत्वभावं समाधत्ते इति जानीमः अग्रिमे एकं भारतं श्रेष्ठं भारतम् इत्याख्ये प्रभागे, यत्र मुदिता वितालः शिक्षयति संस्कृत हिन्दी मणिपुरेति तिसृषु भाषासु पञ्चवाक्यानि। प्रथमं वाक्यमस्ति इदं जगत् 7 खंडेषु विभक्तमस्ति। पहला वाक्य है यह संसार 7 खंडों में विभाजित है। मणिपुरी में पृथ्वी असि स्वरूप तरे ठोकना खाइडो की। द्वितीयं वाक्यमस्ति तेषु खंडेषु भारतम भरत खंडे विद्यते। दूसरा वाक्य है इन खंडों में से भारत भरत खंड में विद्यमान है। मणिपुरी में मसीगी मनुंगदा ऐखोई गिलैबाक भारतषु अमनी। तृतीयं वाक्यमस्ति भारतस्य राजधानी दिल्ली नगरं वर्तते। तीसरा वाक्य है भारत की राजधानी दिल्ली है। मणिपुरी में भारत की कोनुंग देहलीनी। चतुर्थं वाक्यमस्ति देहल्याः प्राचीन नाम इंद्रप्रस्थम आसीत्। चौथा वाक्य है दिल्ली का प्राचीन नाम इंद्रप्रस्थ था। मणिपुरी में देहली गी अरिब ममिंग इंद्रप्रस्थ कोरमी। पंचमं वाक्यमस्ति इंद्रप्रस्थम पांडवानाम अपि राजधानी आसीत्। पांचवा वाक्य है पांडवों की राजधानी भी इंद्रप्रस्थ थी। मणिपुरी में पांडव सिंगी कोनुंगशु इंद्रप्रस्थद ओयरम्मी। सम्मान्याः श्रोतारः साम्प्रतम् आन्वीक्षिकी प्रभागे दिसम्बर मासे इतिहासे घटिताः घटनाः प्रस्तूयन्ते। दिसम्बर मासस्य 14 दिनाङ्के प्रसिद्ध नाटककारस्य उपेन्द्रनाथ अश्कवर्यस्य जन्म सञ्जातः। दिसम्बर 15 लौहपुरुषस्य सरदार वल्लभभाई पटेलस्य पुण्यतिथित्वेन आमान्यते। दिसम्बर 17 दिनाङ्के क्रान्तिकारिवीरस्य राजेन्द्रनाथ लाहिड़ीवर्यस्य बलिदान दिवसो मान्यते। दिसम्बर मासिके 18 दिनाङ्के संत गुरुः घासीदासो जन्म लेभे। अपि च दिसम्बर 19 दिनाङ्के अमर बलिदानी अशफाक उल्ला खां अथ च रामप्रसाद बिस्मिलवर्यस्य बलिदान दिवसः सम्मान्यते। श्रोतारः अस्माकं प्रयासस्य सार्थकतां सर्वथा सप्रमाणं समुपादयति भवतां परामर्शान्विता प्रतिपुष्टिः। कार्यक्रमविषये भवतां विचारान् सम्प्रेषयितुम् अस्माकं ईमेल सङ्केतोऽस्ति संस्कृतसाप्ताहिकी SANSKRITSAAPTAAHIKEE@gmail.com। अस्माकं लघुप्रयासेन सुरभारत्याः पुनर्प्रचारः समुपासकानां च हितं सेत्स्यति चेत् अस्माकं सफलं श्रमम् इति निगद्य विरमामः। नमो नमः।